अथ श्रीसूक्तम्। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदमावह तां मावह जातवेद लक्ष्मीमनपगामिनीं जस्यां हिरण्यं विन्देयं कामसं पुरुषानहम् अश्वो पूर्वं रथमध्यं हस्तिना आद प्रबद्धिनीं श्रियं देवीमुपहये श्रीर्मा देवी जुषतां कांसोऽस्मि तं हिरण्यप्रकरा आमाद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितं पद्मवर्णं त्वमिहोपहये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवदृष्टा आमुदारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षत्थ बिल्लोः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसख कीर्तेश्च मणिना सह प्रादुर्भूतस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निर्नुद मे गृहात् गन्धद्वारं दूराधर्षं नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां त्वामिहोपहये श्रियं मनसः काममाकूतिं वाचः सत्यमसि मयि पशूनां रूपमन्नस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजाभूता मयि स अम्भव कर्दम श्रियं वासय मे कूले मातरं पद्ममालिनीम् अपसृजन्तु स्निग्धानि चिक्लीतवस मे गृहे निज देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदमावह आर्द्राजकरिणीं जष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदमावह तां मावह जातवेद लक्ष्मीमनपगामिनीं जस्यां हिरण्यं प्रभूतं गावो दास्य स्वान् विन्देयं पुरुषानहं जसूचि प्रयत भूत्वा जुहुया आदाज्यमन्वहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत् पद्मानने पद्म ऊरु पद्माखी पद्मसम्भवे त्वं मां भजस्व पद्माखी येन सौख्यं लभाम्यहम्। अश्वदायी च गोदायी धनदायी महाधने धनं मे जुषतां देवी सर्वकामांश्च देहि मे पद्मानने पद्मवि पद्मपत्रे पद्मप्रिये पद्मदला आयताक्षी विश्वप्रिये विष्णुमनोऽनुकूले त्वत्पादपद्मं मयि सन्निधश्चो पुत्र पौत्र धनं धान्यं हस्त्यस्वा आदि गवेरथम् प्रजानां भवसि माता आयुष्मन्तं करोतु मां धनमग्निर्धनं वायुर्धनं सूर्यधनं वसुः धनमिन्द्र बृहस्पतिर्वरुण धनमश्नुते वैनतेय सोमं पिब सोमं पिबतु वृत्रः समं धनस्य समीन मह्यं ददातु समिनी न क्रोध न च माश्चर्यं न लोभ नाशुभा आमतिः भवन्ति कृत पुण्यानां भक्तानां श्रीसूक्तं जपेत् वर्षन्तु ते विभावरि दिवो अभ्रस्य विद्युतः रोहन्तु सर्वबीजान्यव ब्रह्म दिशो अजहि जासा पद्मासनस्था विपुलकटितटी पद्मपत्रायताक्षी गम्भीरावर्तनाभिस्तनभरनमिता शुभ्रवस्त्रोत्तरीया लक्ष्मीर्दिव्यैर्गजेन्द्रैर्मणिगणखचितैः स्थापिता हेमकुम्भै नित्यं सा पद्महस्ता मम वसतु गृहे सर्वमाङ्गल्ययुक्ता लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं। दासीभूत समस्त देववनितां लोकैक दीपाङ्कुरां श्रीमानमन्दकटाक्षलब्ध विभव ब्रह्मेन्द्र गंगाधरां त्वां त्रैलोक्य कुटुम्बिनी सरसिजं वन्दे मुकुन्द प्रियां सिद्धलक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मी सरस्वती श्रीलक्ष्मीर्वरलक्ष्मीश्च प्रसन्ना भव सर्वदा वराङ्कुशौ पाशमभितिमुद्रां करैर्वहन्तीं कमलासनस्थां बलार्ककोटिप्रतिभां त्रिनेत्रां भजेऽहमाद्यां जगदीश्वरीं त्वां सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणी नमोऽस्तुते। सरसिजनिलये सरोजहस्ते धवलतरां शुक्लगन्धमाल्य शोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीद मह्यं विष्णुपत्नीं क्षमां देवीं माधवीं माधव प्रियां विष्णुप्रिय सखीं देवीं नमाम्यच्युतवल्लभां महालक्ष्मीं च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। श्रीर्वर्चस्य मायुष्यमारोग्यमाविधात पवमानं महीयते धनं धान्यं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः ऋणरोगादिदारिद्र्यपापक्षुदपमृत्यवः भयशोकमनस्तापा नश्यन्तु मम सर्वदा। ॐ।